व्याख्या मुद्रां कर सरसिजै पुस्तकं शंखचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्य व्याख्याने। मान्याः साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य प्रथमपादस्य विचारः चलति। अद्य न सम्प्रसारणे सम्प्रसारणम् अथ च वश्चास्यान्यतरस्यां किति इति सूत्रद्वयस्य व्याख्यानं जायमानं विद्यते। तत्रादौ न सम्प्रसारणे सम्प्रसारणम् इति सूत्रे कीदृशः विचारः काशिकाकारेण विहितः इत्तावत् विचार्यते। अत्र काशिकाकारः कथयति सम्प्रसारणे परतः पूर्वस्य यणः सम्प्रसारणं न भवति इति। सामान्येन अयमेव अर्थः एतस्य सूत्रस्य वर्तते। अर्थात् सम्प्रसारणे परतः पूर्वस्य यणः सम्प्रसारणं न भवति। यथा अत्र व्यधधातुः वर्तते, यदा अत्र सम्प्रसारणं भवति तदा पूर्वम् अत्र परस्य यणः सम्प्रसारणं भवति। तेन व्यघटकस्य यकारस्य सम्प्रसारणे सति इकारे विध इति रूपं जायते। तेन क्ता प्रत्यये कृते सति विद्धः इति भवति। एवमेव व्यच धातुः वर्तते, तत्रापि यकारस्यैव पूर्वं सम्प्रसारणं भवति, तेन विचितः इति भवति। व्यय अत्रापि वघटकस्य यकारस्य पूर्वं सम्प्रसारणं, तेन क्ता प्रत्यये कृते संवेतः इति रूपं जायते। तात्पर्यमिदं वर्तते यत् एतत् सूत्रसामर्थ्यात् परस्यैव यणः पूर्वं सम्प्रसारणम् अनन्तरं तत्कृतः निषेधः भवति इति नियमः अत्र वर्तते। अत्र अग्रे काशिकाकारः वदति एकयोगलक्षणमपि सम्प्रसारणम् अतएव वचनात् प्रथमं परस्य यणः सम्प्रसारणं क्रियते, पूर्वस्य च प्रसक्तं प्रतिषिध्यते। अर्थात् पूर्वस्य यणः परस्य यणः पूर्वं सम्प्रसारणं, पूर्वस्य च तस्मिन् परे तत्र निषेधः भवति, अन्यथा न सम्प्रसारणे सम्प्रसारणम् इति सूत्रव्यर्थं स्यात् इति कृत्वा परस्य यणः पूर्वं सम्प्रसारणं, पूर्वस्य च तस्मिन् परे निषेधः भवति। सम्प्रसारणम् इति वर्तमाने पुनः सम्प्रसारणग्रहणं विदेशस्थस्यापि सम्प्रसारणस्य प्रतिषेधो यथा स्यात्। किं तात्पर्यम् एतस्य? यत् अत्र कथयति सम्प्रसारणम् इति वर्तमाने पुनः सम्प्रसारणग्रहणं विदेशस्थस्यापि सम्प्रसारणस्य प्रतिषेधो यथा स्यात्। अत्र श्वयुव मघोना मतद्धिते इति सूत्रेण अत्र सम्प्रसारणं भवति। तत्र युवन् इति शब्दे अत्र वकारस्य सम्प्रसारणं भवति। तात्पर्यं किं भवति? यत् मध्ये व्यवधानस्यापि सत्त्वात् अत्र यतोहि अत्र लिखा भवति विदेशस्थस्य। विदेश इत्यस्य अर्थः भवति विभिन्नः देशः विदेशः। तेन अत्र भिन्नस्यापि भवति इत्यर्थः। यथा युवन् इत्यत्र पूर्वं यकारः वर्तते, यु इति, या इति, अनन्तरम् उकारः, अनन्तरं वकारः। अत्र वकारस्थः अत्र व इत्यत्र वकारः वर्तते, तथापि तत्र भवति
अतः विदेशस्थ से विभिन्न देशस्थः यः वर्तते तस्यापि भवति इत्यर्थः। अन्यथा नियमः भवति अनन्तरस्य विधिर्भावति प्रतिषेधो वा इति नियमात् अत्र प्राप्तः न स्यात् सम्प्रसारणं, तथापि अत्र अनेन क्रियते एतस्य तात्पर्यं जायते। सम्प्रसारण ग्रहण सामर्थ्यादेव पूर्वस्य प्रतिषेधे वक्तव्ये सवर्ण दीर्घत्वम् एकादेशः न स्थानीयवत् भवति, अर्थात् सम्प्रसारण ग्रहण सामर्थ्यादेव पूर्वस्य प्रतिषेधे वक्तव्ये सवर्ण दीर्घत्वम् एकादेशः न स्थानीयवत् भवति इति ज्ञायते। अतः स्थानीयवत् भावात् अत्र न कर्तुं शक्यते। सतीव स्थानीयत्वे व्यवधानमेव एतावद् आश्रयिष्यते। सति वा स्थानीयत्वं चेत् स्थानीयत्वं भवति अपि तर्हि व्यवधानं मत्वा अत्र तस्य व्यवधानमेव एतावत् आश्रियते, अर्थात् व्यवधानं तत्र गृहीत्वा तत्र कार्यं निषिध्यते। ऋचि अत्र एकं वार्तिकं वर्तते। ऋचि त्रेरुत्तर पदादिलोपश्छन्दसि। ऋचि परतः त्रेः सम्प्रसारणं भवति। ऋचि परतः त्रेः सम्प्रसारणं भवति। उत्तर पदादिलोपश्च छन्दसि विषये यथा तत्र तिस्रः ऋचः यस्मिन् तत् इति विग्रहे अत्र त्रिशब्दः ऋच शब्दः। अत्र ऋच इत्यत्र उत्तरपदस्य आदेः ऋकारस्य लोपः भवति। त्रिघटकस्य रेफस्य अत्र सम्प्रसारणे कृते तत्र ऋकारः भवति सम्प्रसारणेन। तत्र सम्प्रसारणचित् पूर्वरूपे सति अत्र त्रि इति रूपं भवति। तेन त्रिचं सूक्तम् इति स्वरूपं जायते। त्रिचं साम अत्र ऋग्भू पथा मानक्षे इति सूत्रेण समासान्त अप्रत्ययो भवति। तेन त्रिचं साम त्रिचं सूक्तं भवति। छन्दसि इति किं? त्रिचं कर्म। त्रिचं कर्म इत्युक्ते अत्र सम्प्रसारणं तु भवति किन्तु ऋकारस्य तत्र लोपादिकार्यं न भवति। तेन त्रिचं कर्म इति भवति। अत्र सम्प्रसारणम् अपि न भवति। अत्र अपि तु ह्यणि सति त्रिशम् इति रूपं जायते। अग्रे तावत् अपरं वार्तिकं वर्तते। रयेर्मतौ बहुलं। रय् शब्दश्छन्दसि विषये मतौ परतः बहुलं सम्प्रसारणं भवति। अर्थात् रय् शब्दस्य छन्दसि विषये मतौ परतः अर्थात् मतु प्रत्यये परे बहुलतया सम्प्रसारणं भवति। आरेवा नेतु नो विषः। अत्र रय्वान् इत्यत्र रय्वान् पुष्टिवर्धन अत्र वर्तते। तो अत्र रय् शब्दात् रय् अस्ति अस्य इति विग्रहे अत्र मतुपि सति रय्वान् इत्यत्र रय् घटकस्य यकारस्य सम्प्रसारणे तत्र सम्प्रसारणाच्च इति तत्र पूर्वरूपे सति र इ इत्यवस्थायां गुणे सति रे मत इति भवति। मकारस्य वकारे स्वादिकारे सति रेवान् इति जायते। तो अत्र बाहुल्यः भवति, क्वचित् भवति क्वचित् न भवति। यदा भवति तदा रेवान् एतु न विषः इति भवति। यदा न भवति रय्वान् पुष्टिवर्धन अत्र रय्वान् इति भवति रूपम्। तो एवम् एतत् सूत्रस्य व्याख्यानं काशिकाकारेण विहितमस्ति। वयं तावत् अधुना भाष्यदृष्ट्या विचारयामः न सम्प्रसारणे सम्प्रसारणमिति सूत्रम्। तत्र भाष्यकारः एतस्य सूत्रस्य तत्र प्रयोजनमेव पूर्वं विचारयति। किमर्थम् एतत् सूत्रम्, किमर्थम् इदमुच्यते इति भाष्यपङ्क्तिः। तदा उच्यते वचिस्वपि यजादीनां च ग्रहादीनां च सम्प्रसारणम् उक्तम्। तत्र यावन्तः यणः सर्वेषां सम्प्रसारणं प्राप्नोति इष्यते च परस्य यथा स्यात् न पूर्वस्य इति तच्च अंतरेण यत्नं न सिद्ध्यति इति न सम्प्रसारणे सम्प्रसारणम्। तात्पर्यं किमस्ति? एतस्मात् सूत्रात् प्राक् यानि सूत्राणि सन्ति सम्प्रसारण विधायकानि
तानि सर्वाणि तत्र सामान्येन समेषामपि यणः स्थाने तत्र संप्रसारणं विदधति। तत्र एकः यणः भवेत्, द्वौ वा यणौ भवेतां, त्रयः वा यणः स्युः, सर्वेषां स्थाने तत्र संप्रसारणस्य प्राप्तिर्विद्यते। एतत् सूत्रं किं करोति? कथयति यत्र यणद्वयं यणत्रयं वा विद्यते तत्र सर्वथा परस्य यणः पूर्वं संप्रसारणं भवति। अतएव अत्र उच्यते तत्र यावन्तो यणः सर्वेषां संप्रसारणं प्राप्नोति इष्यते चेत् परस्य यथा स्यात् पूर्वस्य न भवेत्। किन्तु अयं नियमः कदा मान्यः भवेत्? यदा आचार्यस्य पाणिनेः किमपि सूत्रं स्यात् तथाविधम्। यतोहि यावत् कश्चन यत्नः न क्रियते तावत् तथा न भवितुमर्हति। सर्वस्य यणः अत्र संप्रसारणस्य प्राप्तिर्वर्तते। तत्र नियमं विना, यत्नं विना तत्र परस्यैव स्यात् पूर्वस्य न स्यात् इति विचारः न भवितुमर्हति इति कृत्वा अत्र न संप्रसारणम् इति सूत्रम् अत्र क्रियते। एवमर्थम् इदमुच्यते इति भाष्यकारः कथयति। किमन्येऽपि एवं विधयो भवन्ति। यथा एतत् सूत्रं वर्तते, किम् एवं भूतः विधयः ये सन्ति तेऽपि तथा भवितुमर्हन्ति। कथम्? यथा अतो दीर्घो य इति सूत्रं वर्तते। एतत् सूत्रं कथयति अदन्ताङ्गस्य दीर्घः भवति ययादौ सुपि परे, ययादौ प्रत्यये परे, अनन्तरं सुपि च इति सूत्रं वर्तते। तत्सूत्रं कथयति अदन्ताङ्गस्य दीर्घः भवति ययादौ सुपि परे इति एवं रूपेण वर्तते। तो अत्र किं भवति? घटाभ्याम् इत्यत्र घट इत्यत्र टकार घटकस्य अकारस्यैव अत्र दीर्घः भवति। यद्यपि सामान्येन अतो दीर्घो य इत्युक्ते तत्र सामान्यः यः कश्चन अकारः तस्य दीर्घः भवति सुपि परे, अयादिसु परे, यादि प्रत्यये च परे। तो घटाभ्याम् अकार मात्रस्य दीर्घत्वं कस्मान् न भवति इति नियमः वर्तते। तदा उच्यते अस्त्यत्र विशेषः। इयमत्र परिभाषा उपतिष्ठते अलोन्त्यस्य इति। तदा उच्यते ननु च इदानीम् एतया परिभाषया इहापि शक्यम् उपस्थातुम्। यत्र अकारद्वयं तत्र परस्य अकारस्य पूर्वं दीर्घः अनन्तरं तत्कृतः निषेधः स्यात्। न चेदानीम् एतया परिभाषया इहापि शक्यम् उपस्थातुम् उच्यते नेस्तः। न हि बचस्वप्यजादीनां ग्रहादीनां च अन्त्यः यण् अस्ति। यादीनां वच्यादीनां गृहादीनां कश्चन अन्त्यः यण् नास्ति यस्य एवं भूतः विचारः तत्र स्यात्। किन्तु अत्र तथा वर्तते। एवं तर्हि अनन्त्यविकारेऽन्त्यसदेशस्य कार्यं भवति इति अन्त्यसदेशः यः यण् तस्य कार्यं भविष्यति। अनन्त्यविकारे अन्त्यसदेशस्य कार्यं भवति इति नियमः। तेन अन्त्यसदेश सदेशानां समीवर्ती देशः तस्य तथा भूतः यः यण् तस्य अत्र संप्रसारणरूपं कार्यं भवति। नैतस्याः परिभाषाः सन्ति प्रयोजनानि। एतस्याः परिभाषायाः प्रयोजनानि न सन्ति इति कृत्वा तथा नियमः क्रियते। एवं तर्हि अत्र आचार्यप्रवृत्तिर्ज्ञापयति न सर्वस्य यणः संप्रसारणं भवति इति यदयं न्यायः यदयं प्यायः पी भावं शास्ति तेन गायते सर्वस्य यणः संप्रसारणं न भवति। प्रश्नः भवति कथं कृत्वा ज्ञापकं भवति, ज्ञापकस्य स्वरूपं किं स्यात् इति तावत् उच्यते। तत्र यदयं प्यायः पी भावं शास्ति, प्यायः पी इति आदेशः भवति। अत्रापि अकारस्य संप्रसारणे कृते सति अत्र पी इति रूपं स्यात्। पुनः अत्र प्यायः यकार संप्रसारणस्य का आवश्यकता वर्तते?
किन्तु आचार्यः जानाति चेत् पूर्वस्य यणः सम्प्रसारणं क्रियते न सम्प्रसारणे सम्प्रसारणम् इति सूत्रं व्यर्थं स्यात्। प्रायः अत्र यणद्वयं पूर्वयकारः अपरयकारश्च तत्र नियमः चेत् एवं भूतः भवति तर्हि अत्र यकार द्वितीयस्य यकारस्य सम्प्रसारणं पूर्वं स्यात् यकारस्य सम्प्रसारणं पश्चात् न भवितुमर्हेत् तत्कृतः निषेधः स्यात् इति प्रायः पी भावं शास्ति। कथं कृत्वा ज्ञापकम् इति अत्र उच्यते। पी भाव वचने एतत् प्रयोजनम् आपीनो अन्धुः आपीनम् ऊधः एतत् रूपं यथा स्यात्। यदि चात्र सर्वस्य यणः सम्प्रसारणं स्यात् पी भाव वचनम् अनर्थकं स्यात्। संप्रसारणे कृते संप्रसारण पर पूर्वत्वे द्वयोः इकारयोः एकादेशे कृते अत्र आपीनः अन्धुः आपीनम् ऊधः इति रूपं स्वयमेव स्यात्। अर्थात् प्रायः इत्यत्र तत्र पूर्वस्य यकारस्य सम्प्रसारणं इति पूर्वरूपम् अनन्तरं द्वितीयस्य यकारस्य सम्प्रसारणम् उभयोः इकारयोः मध्ये अत्र दीर्घे एकादेशे सति पा ई इत्यवस्थायां पी इति रूपं स्यात्। ता प्रत्यय तकारस्य नकारे कृते पीनः इति रूपं स्यात्। आपीनः अन्धुः आपीनम् ऊधः इति रूपं स्यादेव। अतः अत्र कथम् अत्र प्रायः पी इति सूत्रम् अत्र कृतं वर्तते। तथैव उक्तं यदि चात्र सर्वस्य यणः सम्प्रसारणं स्यात् पी भाववचनम् अनर्थकं स्यात्। संप्रसारणे कृते संप्रसारण पूर्व परपूर्वत्वे द्वयोः इकारयोः एकादेशे अत्र आपीनः इति रूपं सिद्धं स्यात्। आपीनः अन्धुः आपीनम् ऊधः इति प्रयोगः तत्र दृष्टः स्यात्। किमर्थम् एतत् सूत्रम्? किन्तु आचार्यः पश्यत्यु आचार्यः न सर्वस्य यणः सम्प्रसारणं भवति। सर्वस्य यणः सम्प्रसारणं न भवति। कस्यचित् एकस्यैव यणः सम्प्रसारणं स्यात्। अत्र पूर्वस्य यणः सम्प्रसारणं न भवितुमर्हेत् परस्य यणः सम्प्रसारणं स्यात्। तेन पी भावस्य स्वरूपं तथा न भवितुमर्हेत् इति कृत्वा प्रायः पी इति सूत्रं पृथक् तत्र कथितं वर्तते। सः प्रायः इत्यस्य स्थाने पी इति भावं करोति। तेन आपीनम् ऊधः आपीनः अन्धुः इति रूपं जायते। भाष्यकारः एतद्विषये कथयति एतत् प्रयोजनं नास्ति एतत् ज्ञापकं न भवितुमर्हति नैतदस्ति ज्ञापकम्। सिद्धे हि विधिः आरभ्यमाणः ज्ञापको भवति। अर्थात् यदा केनापि अन्येन सिद्धे अत्र यः विधिः आरभ्यते स एव ज्ञापकः भवति न च प्रायः सम्प्रसारेण सिद्ध्यति। अत्र प्रायः यदा सम्प्रसारणं क्रियते तत्र परस्य यकारस्य सम्प्रसारणे कृते सति तादृशं स्वरूपं न भवितुमर्हेत्। सम्प्रसारणे हि सति अन्त्यस्य प्रसज्येत्। तदर्थमेव अत्र प्रायः पी इति सूत्रं कृतं वर्तते। येन आपीनः अन्धुः इति प्रयोगः सिद्धः स्यात्। तदा उच्यते एवमपि ज्ञापकमेव एवमपि ज्ञापकं भवति। कथं ज्ञापकं भवति? प्रायः इति नैषा स्थानषष्ठी। अत्र प्रायः इत्यत्र स्थानषष्ठी नास्ति। का तर्हि विशेषणषष्ठी वर्तते। प्रायः यः यण इति तस्य पी भावः भवति इति एवं रूपेण तात्पर्यं। तद् ज्ञापयति आचार्यः न सर्वस्य यणः सम्प्रसारणं भवति यदयं प्रायः पी भावं शास्ति। एवम् अत्र एवमपि अनैकान्तिकमेतत् एतद् वर्तते। एतावद् ज्ञाप्यते न सर्वस्य यणः सम्प्रसारणं भवति। तत्र कुतः एतत् परस्य भविष्यति न पूर्वस्य इति उच्यते। उच्यमानेऽपि एतस्मिन् सूत्रे कुतः एतत् परस्य भविष्यति न पुनः पूर्वस्य इति अत्र विचारः जायते। तदा अत्र भाष्यकारः कथयति एकयोगलक्षणं खल्वपि सम्प्रसारणम्। एकयोगलक्षणमपि सम्प्रसारणं भवति। तद् यदि तावत् परम् अभिनिर्वृत्तं पूर्वमपि अभिनिर्वृत्तमेव। अत्र पूर्वम् अभिनिर्वृत्तं चेत् तर्हि पूर्वमपि अभिनिर्वृत्तं भवति। प्रसक्तस्य च अनभिनिर्वृत्तस्य प्रतिषेधे निवृत्तिः
अर्थात यत् प्राप्तं भवति तत्र अप्राप्तस्य प्रतिषेधं विधाय तत्र तादृशं स्वरूपं तस्य भवति। अतः उच्यते यत् प्रसक्तस्य च अनभिनिर्वृत्तस्य प्रतिषेधे निवृत्ति शक्या कर्तुं न अभिनिर्वृत्तस्य। कथम् एवं नास्ति पूर्वं यत् तत्र सम्प्रसारणं स्यात् अनन्तरं तस्य निषेधः स्यात्। कथमिति यो हि भुक्तवन्तं ब्रूयात् मा भुङ्क्तः इति किं तेन कृतं स्यात्। यः भोजनं कृतवान् पुनः कश्चन कथयति अयि भो तुभ्यम् अत्र भोजनं न दास्यते, तदा सः तत्र तस्य कृते तत्र निषेधस्य अथवा तस्य दण्डस्य न किमपि प्रयोजनं, यतोहि पूर्वं सः भुक्तवान् वर्तते। तेवम् अत्रापि तथा उक्तं यो हि भुक्तवन्तं प्रतिभूयात् मा भुक्तवन्तं प्रतिभूयात् मा भुक्तः किं तेन कृतं स्यात्। अर्थात् तस्य कथनस्य किमपि प्रयोजनं नासीत्यर्थः। अथाहि पूर्वम् अनभिनिर्वृत्तं परमपि अनभिनिर्वृत्तमेव। यदा पूर्वम् अनभिनिर्वृत्तं भवति परमपि अनभिनिर्वृत्तमेव भवति। अर्थात पूर्वं यत् अप्रवृत्तं तत्र परमपि अप्रवृत्तमेव। तत्र निमित्त संश्रयः अनुत्पन्नः न संप्रसारणे संप्रसारणे। तत्र निमित्त संश्रयः अनुत्पन्नः। अर्थात लक्ष्ये लक्षणस्य अत्र नियमः वर्तते। लक्ष्ये लक्षणं सकृते प्रवर्तते कृत्वा यदा संप्रसारणं प्राप्नोति परस्य यणः पूर्वं संप्रसारणं पूर्वस्य तस्य यणः संप्रसारणस्य निषेधः भवति अनेन सूत्रेण। अत्रोच्यते नैष दोषः यत्तावत् उच्यमानेपि एतस्मिन् कुत एतत् परस्य भविष्यति न पूर्वस्य। अर्थात् न संप्रसारणे संप्रसारणम् इति सूत्रं वर्तते। भवतु नाम एतस्य कथनं तादृशं वर्तते यत् संप्रसारणे परे पूर्वस्य यणः संप्रसारणं न भवति। अत्र इह इंगितेन चेष्टितेन निमिषितेन महता वा सूत्र प्रबंधेन आचार्याणाम अभिप्रायः गम्यते। अर्थात इंगितं भवति या निमिषितम् अर्थात केनापि तेन तत्र निमिषितेन महता वा सूत्र प्रबंधेन आचार्याणाम अभिप्रायः गम्यते। एतदेव ज्ञापयति परस्य भविष्यति न पूर्वस्य। एतद् ज्ञापनं भवति पूर्वस्य परस्य यणः पूर्वं संप्रसारणं भवति परस्य पूर्वस्य यणः संप्रसारणं भवति। यदयं संप्रसारणे न संप्रसारणे संप्रसारणम् इति प्रतिषेधशास्त्रं पाणिनिः कथयति तेन ज्ञायते परस्य यणः एव पूर्वं संप्रसारणं भवति पूर्वस्य यणः पूर्वं संप्रसारणं न भवति। अग्रे तावत् उच्यते यदपि उच्यते एकयोगलक्षणं खल्वपि संप्रसारणं भवति तावत् तत्र परम अभिनिर्वृत्तं पूर्वमपि निर्वृत्तमेव प्रसक्तस्य च अनिर्वृत्तस्य प्रतिषेध निवृत्ति शक्या कर्तुमिति। तात्पर्यं किमस्ति? एक योग लक्षणं खल्वपि संप्रसारणं भवति। संप्रसारण एक योग लक्षण अर्थात एकस्मिन् एव तत्र प्रयोगे अत्र उभयोः तत्र यणोः संप्रसारणस्य प्राप्तिर्भवति। तत्र परम अभिनिर्वृत्तं परस्य यदा प्राप्ति होती पूर्वस्य प्राप्तिर्जाता एव किंतु तस्य प्रसक्तत्वं वर्तते। तत्र अभिनिर्वृत्तत्वं नास्ति। प्रसक्तस्य च अनभिनिर्वृत्तस्य अत्र प्रतिषेधेन निवृत्तिः अत्र कर्तुं शक्या इति तात्पर्यम्। अर्थात् तत्र प्राप्तिर्तु भवति किंतु कार्यनिष्पत्तिर्न जायते। परस्यैव यणः अभिनिर्वृत्तिर्भवति पूर्वस्य यणः अनभिनिर्वृत्तिर्भवति। एवं तात्पर्यं वर्तते न वयं पूर्वस्य प्रतिषेधं शिष्मः अपितु स्वयमेव तस्य अनभिनिर्वृत्तिर्भवति तात्पर्यं जायते। किं तर्हि क्रियते तत्र भगवता संप्रसारणाश्रयं यत् प्राप्नोति तस्य प्रतिषेधम्। अर्थात् संप्रसारण संज्ञाम् उद्दिश्य यत् यत् कार्यं प्राप्नोति तस्य प्रतिषेधः अस्माभिः अनेन क्रियते। तथा पूर्वत्वे प्रतिसिद्धे यणादेश सिद्धं तथा पूर्वस्य यदा प्रतिषेधः भवति परस्यैव यणः स्थाने अत्र संप्रसारणारूप आदेशे कृते सति सर्वं सिद्ध्यति। अग्रे तावत् पुनः विचार्यते
यद्यप्युच्यते अथापि पूर्वम अनभिनिर्वृत्तम परम अप्यभिनिर्वृत्तमेव। यदा पूर्वस्य यणः संप्रसारणस्य प्राप्तिर्न भवति तर्हि परस्यापि यणः संप्रसारणस्य प्राप्तिर्न भवति। कथमिति? निमित्त संशयः अनुत्पन्नः, अर्थात यन्निमित्तम् आदाय संप्रसारणस्य प्राप्तिर्भवति तन्निमित्तमेव अनुत्पन्नं वर्तते। तादर्थात् ताच्छब्दं भविष्यति। अर्थात तत्र तादर्थाच्छब्दम् अर्थात तस्मै अर्थात तदर्थात तस्य अभावः तादर्थ्यम्। तो तदर्थाय तस्य कार्यस्य अभिनिर्वृत्ताय ताच्छब्दं तत्शब्दम् अत्र देयं भवति। किं कथं? यथा इन्द्रार्थः स्थूणः इन्द्र इति यागकर्मणि यः स्थूणः वर्तते तम इन्द्रं मत्वा पूजा भवति। स्थूणः नाम स्तम्भः, यज्ञगतः स्तम्भः भवति, स्थूणः कथ्यते। तो स्थूणः इन्द्रः, इन्द्रार्थः स्थूणः इन्द्रः भवति। एवं यहापि संप्रसारणार्थं संप्रसारणार्थं यद् वर्तते तत् संप्रसारण पदेन उच्यते। तद्यत् संप्रसारणं प्रसारणं तस्मिन् प्रतिषेधः भविष्यति। तो संप्रसारणार्थं यत् संप्रसारणं तस्मिन् प्रतिषेधः भवति, अर्थात तस्य स्थाने संप्रसारणं भवति इत्यर्थः। अग्रे तावत् वार्तिकावतरणाय तत्र विचारः क्रियते। अथ संप्रसारणमिति वर्तमाने पुनः संप्रसारण ग्रहणं किमर्थम्? अत्र यतो हि न संप्रसारणे संप्रसारणम् इत्यस्मात् पूर्वम् अत्र वह संप्रसारणम् इत्यत्र संप्रसारण शब्दः आगतः, तेनैव अत्र कार्यं स्यात्। पुनः अत्र संप्रसारणम् इति कथनं किमर्थम् इति प्रश्नः जायते। अत्र वार्तिककारः वदति संप्रसारण प्रकरणे पुनः संप्रसारण ग्रहणम् अतो अन्यत्र संप्रसारण प्रतिषेधार्थं। संप्रसारण से प्रकरणमेव विद्यते, संप्रसारण विदधाति। पुनः संप्रसारण ग्रहणम् अत्र कथं वर्तते? न संप्रसारणे इत्येव भवतु नाम सूत्रम्। पृथक्तया संप्रसारण इति कथनस्य का आवश्यकता वर्तते? तो प्रसारण इति वर्तमाने पुनः संप्रसारण ग्रहणे एतत् प्रयोजनं विदेशस्थमपि यत् संप्रसारणं तस्य प्रतिषेधो यथा स्यात् यथा पूर्वम् उक्तम्। यत्र भिन्नदेशस्थम् अपि भिन्नदेशस्यापि यणः संप्रसारणस्य प्राप्तिर्भवति। यथा व्यध इत्यत्र व्यधो लिटि इति विव्यथे इति रूपं वर्तते। एतत् प्रयोजनं कथितं वर्तते। भाष्यकारस्तु कथयति एतत् प्रयोजनं तु न भवतु परन्तु हलादिशेषापवादः अत्र संप्रसारणम्। अत्र हलादिशेषस्य अपवादः अत्र संप्रसारणं वर्तते। अर्थात् हलादिशेषं विधाय अनन्तरं संप्रसारणाधिकार्यं भवति। तदिक उच्यते इदं तर्हि प्रयोजनं वर्तते श्वयुव मघो नाम तद्धिते। अत्र युवनिति शब्दात् शशि प्रत्यय ट प्रत्यय ङे प्रत्यय अत्र संप्रसारणाधिकारम् अनेन सूत्रेण भवति। तेन यूना यूने इति रूपं तस्य सिद्ध्यति। परस्य वकारस्य यणः पूर्वं संप्रसारणं भवति, तस्मिन् परे अत्र न संप्रसारणे संप्रसारण इत्यनेन निषेधात् पुनः यकार संप्रसारणं तत्र न भवति। उच्यमानेपि एतस्मिन् न सिद्ध्यति। किं कारणं न सिद्ध्यति उच्यते? उकारेण व्यवधानात्। यथा पूर्वम् उक्तमासीत् अत्र उकारस्य व्यवधानं भवति। कार्यं कुत्र भवति? अनन्तरस्य विधिर्वा प्रतिषेधो अनन्तरस्य विधि प्रतिषेधो वा भवति। अतः अत्र न भवितुमर्हति। उकारेण व्यवधानात् एकादेशे कृते नास्ति व्यवधानम्, किन्तु एकादेशे कृते अत्र व्यवधानं न भवति। एकादेशः पूर्वविधौ स्थाने भवति स्थानभावात् व्यवधानमेव। एवं तर्हि किं करणीयम्? समानाङ्गग्रहणं च कर्तव्यम्। न संप्रसारणे संप्रसारणं समानाङ्गे एतत् सूत्रस्य रूपं स्यात्। तदा उच्यते सूत्रे समानांग ग्रहणस्य आवश्यकता भवति। तदैव तादृशः अर्थः आगच्छेत्। समानांग ग्रहणं च करणीयम्। उच्यते समानांग ग्रहणं च कर्तव्यम्
न संप्रसारणे संप्रसारणम समानांगे इति सूत्रस्य स्वरूपं करणीयम्। तदा उच्यते अतिरिक्तं वार्तिकं वर्तते तत्र उपो शुषि दोषः। अत्र दोषः भवति कुत्र उपो शुषि अत्र दोषः भवति। उपो शुषः उपो शुषे उपो शुषि इत्यत्र अत्र उपो शुषि इति कथं रूपं भवति उच्यते उपपूर्वात् वस धातुः वर्तते। तो वस धातोः भाषायां सदवसश्रुवः इति अत्र क्वादेश क्वसु आदेश विधानात् भूत सामान्य अत्र लिटः अनुमानं भवति। अत्र क्वसु प्रत्ययः भवति। वस धातु अत्र क्वसु प्रत्ययः। क्वसि इत्यत्र वस अवशिष्यते। वस धातोः अत्र संप्रसारणे कृते सति उष इति रूपं जायते। उष वस अत्र उकारस्य वस घटकस्य उकारस्य संप्रसारणे उसो तत्र उषुष इति भवति। उप इति उपसर्गः तेन उपोपुष उपोषुष इति भवति। तत्र तृतीयैकवचने उपोषुषा इति, तृतीया चतुर्थी एकवचने उपे सुषे इति, सप्तमी एकवचने उपोषुषि इति रूपम्। एवम् एतस्य स्वरूपम् अत्र दत्तं वर्तते। अग्रे तावत् कथयति वार्तिककारः न वा यस्याङ्गस्य प्रसारण प्राप्तिस्तस्मिन् प्राप्ति प्रतिषेधात्। अर्थात अत्र समानांग्रहण से आवश्यकता नास्ति। न वा एष दोषः। किं कारणं यस्य अंगस्य संप्रसारण प्राप्तिः तस्मिन् द्वितीया प्राप्ति स प्रतिषेध्यते। अर्थात यस्य अंगस्य संप्रसारण से प्राप्तिर्भवति तस्मिन् तत्र अंगस्य विषये द्वितीया प्राप्तिः भवति स प्रतिषेध्यते। अत्र च वसिः क्वसौ अंगम्। अत्र वसिः क्वसु प्रत्यय विषये अंगम वर्तते। क्वस्वन्तं पुनः विभक्तौ अर्थात अत्र विभक्तौ पर क्वस्वन्तं अत्र संप्रसारणं भवति। यस्याङ्गस्य संप्रसारण प्राप्तिः इत्यनेन किं क्रियते प्रश्नः भवति। अथवा यस्य अंगस्य संप्रसारण प्राप्तिः इत्यनेन किं क्रियते। तदा उच्यते यावद् ब्रूयात् प्रसक्तस्य अनभिनिर्वृत्तस्य प्रतिषेधेन निवृत्ति। अर्थात यावत् कार्यम् अत्र कथ्यते तत् प्रसक्तस्य अनभिनिर्वृत्तस्य एव प्रतिषेधेन निवृत्ति भवति। तादृशी निवृत्ति एव कर्तुं शक्या इत्युक्तं वर्तते। अत्र च यदा वसेः तदा न क्वसो यदा वसः संप्रसारणं भवति अर्थात् वसः घटकस्य वकारस्य यदा संप्रसारणं तदा क्वसु घटकस्य वकार संप्रसारणं न भवति। एवं यदा क्वसु घटकस्य वकार संप्रसारणं तदा वसेः न भवति। अतएव उच्यते यदा वसोः अभिनिर्वृत्तं तदा वसेर्भवति। अथवा यस्याङ्गस्य संप्रसारण प्राप्तिः इत्यनेन किं क्रियते उच्यते यावद् ब्रूयात् असिद्धं बहिरंगमन्तरंगे इति तेन असिद्धत्वात् बहिरंगलक्षणस्य वसु संप्रसारणस्य अंतरंगलक्षणः अत्र प्रतिषेधः प्रथमलक्षणः अर्थात् प्रथम तत्र यः यत् स्वरूपं वर्तते तस्मात् प्रत्ययः भवति इति तात्पर्यं वर्तते। अतएव अत्र उच्यते यावद् ब्रूयात् असिद्धं बहिरंगमन्तरंगे इत्येव न्यायः तत्र आदरणीयः। असिद्धत्वात् बहिरंगलक्षणस्य वसु संप्रसारणस्य अंतरंगलक्षणः प्रतिषेधः न भविष्यति। अत्र वसु इत्यस्य प्राप्तम् अत्र यत् संप्रसारणं तत् अंतरंगलक्षणः प्रतिषेधः स न भविष्यत्यर्थः। अग्रे तावत् वार्तिकं भवति रिचित्रे रुत्तरपदादि लोपश्छन्दसि। यद्यपि एतद् वार्तिकं व्याख्यातं वर्तते
काशिका ग्रंथे तथापि अत्रापि उच्यते रिचित्रे संप्रसारणं वक्तव्यम् उत्तरपदस्य आदेः लोपश्च वक्तव्यः तेन त्रिचम् अत्र तत्र त्रिचं सूक्तम् इत्यत्रापि तथैव वर्तते। अत्र त्रि इति शब्दस्य अत्र तत्र संप्रसारणं भवति। संप्रसारण कृते अत्र समासान्त प्रत्यय च सति त्रिचं सूक्तं त्रिचं सामिति रूपं जायते। छन्दसि इति किम्? त्रिचानि। तो त्रिचानि इत्युक्ते अत्र त्रि रिच इत्यत्र अत्र किं जायते? अत्र केवलं यणि सति त्रिचानि इति रूपं भवति। रयेर्मतौ बहुलम्। रयि शब्दात् मतु प्रत्यय परे संप्रसारणं बहुलता वक्तव्यं तेन क्वचित् भवति क्वचित् न भवति। आरेवान् एतु नो विषः अत्र तु संप्रसारणं जातं। रयिमान् पुष्टिवर्धना अत्र तु न जाता था, वैकल्पिकी प्रवृत्ति अत्र जायते। अग्रे तावत् अपरमपि वार्तिकं भवति। कक्ष्यायाः संज्ञायां मतौ संप्रसारणं कर्तव्यम्। अर्थात कक्षी शब्दात् मतु प्रत्यये परे अत्र मकारस्य वकारादेशः दीर्घादिकं च भवति। तेन अत्र कक्षायाः संज्ञायां मतौ संप्रसारणं कर्तव्यम्। कक्षी अस्ति अस्य इति कक्षीवान् तं कक्षीवन्तं। तत्र कक्षीवन्तम् इत्यत्रापि कक्षायाः संज्ञायाम् अत्र मतौ संप्रसारणं कर्तव्यं। मतु विषये अत्र संप्रसारणं करणीयं। तेन अत्र कथम् अत्र वारणं स्यात्? कक्षीवन्तं य औषियः इति अत्र उक्तं वर्तते। कक्ष्या शब्द अत्र संज्ञा विषये कक्षा अत्र यकारस्य संप्रसारणं भवति। कक्षीवन्तम् इति भवति द्वितीयैकवचने। कण्वः कक्षीवान् अत्रापि तत्र तादृशः प्रयोगः अत्र वर्तते। संज्ञायाम् इति किमर्थं? संज्ञा विषये एव तद् भवति, असंज्ञा विषये तु न भवति। तेन कक्षावान् हस्ति। अत्र कक्षावान् हस्ति इति शब्दे अत्र कक्षा शब्दः अत्र तथा नास्ति, अर्थात् संज्ञा विषये नास्ति, अतः तत्र न वर्तते, अर्थात् संप्रसारणाधिकारी न भवति इत्यर्थः। तो इत्थम् एतत् सूत्रस्य व्याख्यानम् अत्र वर्तते। अत्र अपरं सूत्रं वर्तते वश्चास्यान्यतरस्यां किति। एतस्य सूत्रस्य विषये अत्र काशिकाकारः कथयति यत् अस्य वयः यकारस्य किति लिटि परतः वकारादेशो भवति अन्यतरस्याम्। अत्र वै इति यकारस्य वय इति धातु तस्य धातोः यकारस्य किति लिटि परतः वकारादेशः भवति। कथं भवति? विकल्पेन भवति। यदा अत्र ऊवतुः ऊबुः ऊयतुः ऊयुः अत्र वय इत्यत्र अत्र यदा वकारस्य अत्र संप्रसारणे कृते तत्र वकारादेशे भवति अन्यतरस्यां वश्चान्यतरस्यां किति अत्र किति परे अत्र भवति। तो अत्र वेय धातोः अत्र वकार संप्रसारणे अत्र ऊवतुः ऊबुः ऊयतुः ऊयुः इत्येति रूपेण तस्यैव साधितं वर्तते। किन्तु अत्र वैकल्पिकः संप्रसारण विधिः भवति किति परे भवति। किति इति किम्? उवाय उवैथ। अत्र तु कित्वाभावात् वैकल्पिकः तादृशः प्रयोगः वर्तते। एवं रूपेण काशिका ग्रन्थे सूत्रमेतद् व्याख्यातं वर्तते। अत्र सूत्रे भाष्यग्रन्थः न्यून एव वर्तते। भाष्यकारः एतदेव विचारयति वश्चास्य ग्रहणं
शक्यम कर्तुं वाश्चास्य इति कथं न करणीयम् अन्यतरस्यां किति वेयः न संप्रसारण भवति इत्येव अत्र सिद्धं भवति। प्रश्नः भवति कथं न करणीयम् उच्यते संप्रसारणे कृते उमगादेशे च दीर्घवचनं सवर्ण दीर्घत्वं तेन सिद्धं भवतुः बभुः उवतुः उबुः इति सिद्धिं स्यात् एव। किमर्थम् अत्र वाश्चास्य इत्यस्य कथनं वर्तते। वैरपि नित्यं सिद्धं वैरपि नित्यं यकारस्य प्रतिषेधः संप्रसारणस्य ऊयतुः ऊयुः इति स्यात्। त्रैशब्दं चेह साध्यम् अर्थात् शब्दत्रयम् अत्र असाधनीयं वर्तते। तच्चैवं सति सिद्धं भवति। यथा यद्येवम् उवतुः एवमेव तत्र यथा अत्र बवौ बविथ इति न सिद्ध्यति। बवतुः बभुः उवतुः उबुः इत्यस्य सिद्धिः अत्र स्यात्। अत्र यकारस्य प्रतिषेधः संप्रसारणस्य प्रतिषेधः भवति। तेन ऊयतुः ऊयुः इत्येव भवति। उवतुः उबुः इति तत्र न स्यात्। त्रैशल्यं चेह साध्यं तच्चैव सिद्धं। त्रैशब्दं चेह साध्यं त्रैशब्दम् अर्थात् शब्दत्रयम् अत्र साध्यं वर्तते। तेन अत्र किं भवति ल्यपि च इत्यनेन चकारेण लिट् अनुकृष्यते। तेन लिट् परे तत्र कार्यं वर्तते। तस्मिन् नित्ये संप्रसारण प्रतिषेधे प्राप्ते इयं किति विभाषारभ्य तत्र किति विभाषा इत्यस्य आरम्भः भवति। तेन अत्र संप्रसारणादिकार्यं जायते अन्यत्र न प्रवर्तते। अतएव अत्र प्रदीपकारः वदति अन्यतरस्यां किति वेयः इति सूत्रमत्र कर्तव्यम्। तेन लिटि इत्यनुवर्तनात् किति लिटि वेयः परे संप्रसारण सम्यक्तया विहितमासीत्। तो एवं रीत्या एतस्य सूत्रस्य व्याख्यानं वर्तते। यद्यपि बवौ बविथ इत्यपि इति न सिद्ध्यतः तदा उच्यते ल्यपि च इत्यत्र इत्यनेन चकारेण लिडपि अनुकृष्यते। तस्मिन् नित्ये संप्रसारण प्रतिषेधे प्राप्ते इयं किति विभाषा आरभ्यते अर्थात् किति वैकल्पिकः प्रयोगः भवति तेन रूपत्वयं सिद्ध्यति। इत्थम् एतस्य सूत्रस्य व्याख्यानं भाष्यदृष्ट्यापि सम्पन्नम्। अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं जयतु भारतम्।